ராம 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 ராம. ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 58th Sargam. Here the Hanuman explaining what all the things happened at Sri Lanka. All are requested to pray for yourself, your family and surroundings, and all your neighbors and all the places. Ashtapanjashah sargah Lanka vruddhantagadanam Tadastasya gire shringe mahendrasya mahabalaha Hanumat pramukhaha pritim harayo जग्मुर्धमा प्रीतिमत्सुभे विष्टेषु वानरेषु महात्मसु तं तदः प्रीतिसंहृष्टप्रीतिमन्दं महाकविं जाम्बवान् कार्यवृद्धान्तम् अप्रञ्चिन्तनीलात्मजम् कथं तृष्टा द्वया देवी गतं वा तत्र वर्धते दश्यां वास कथं वृद्ध क्रूरकर्म दशाननः दद्वदः सर्वमेतन्दः प्रबृहि त्वं महाकवे सम्मार्दिता गतं देवी किं चर्षा प्रत्यभाषदः श्रुतार्धसिन्दयिष्यामो भूयः कार्यविनिश्चयं यच्छार्दस्तत्र वक्तव्यो कथैरस्माभिरात्मवन् रषिद्धव्यं च यद्धत्र दद्भवान् व्याकरोतु नः स नियुक्तस्तस्तेन सम्पृष्टतनूरः प्रणम्य शिरसा देव्यै सीतायै प्रत्यभाषत प्रत्यक्षमेव भवतां महेन्द्रक्रात् कमालुप्लुतः उत तेर्दक्षिणां वारं काङ्क्षमाणः समाहितः कच्छदच्च हि मे कोरं विघ्नरूपमिवाभवं काञ्चनं शिखरं दिव्यं पश्यामि सुमनोहरं स्थितं बन्धानमाहृत्य मेने विघ्नं छदं नखम् उपासङ्गव्यदं दिव्यं काञ्चनं नगशद्धमं कृता मे मनसा बुद्धिर्वेद्धव्यो अयं मयेति च बृहतं च मया दश्य लाङ्गूलेन महाकिरे शिखरं सूर्यसङ्कासं व्यतीत्य सहस्रदा व्यवसायं छत्तं भुक्त्वा स होवास महागिरि पुत्रेति मथुरां वाणीं मनप्रक्लातुपन्निव पितृव्यं चापि मां विद्धि शकायं मादरीश्वरः मैनाकमिति विद्यानं निवसन्तं महादतौ भक्षवन्तः पुरा पुत्र बभूव पर्वतोत्तमाः छन्ततः पृथिवीं चेरुर्पादमानः समन्ततः श्रुत्वा नखनां शरितं महेन्द्रभागशासनः कृच्छेद भगवान् भक्षान् वज्रेण क्षतां सहस्रश अहं तु मोषितस्तस्माद्वा पित्रा महात्मनाः मारुदेन तथा वत्स प्रक्षिब्धो अस्मि महेर्नव रामस्य च मया हाव्ये वर्धितव्यमरिन्दमः रामो धर्मप्लुतां श्रेष्ठो महेन्द्रः समविग्रमः एतच्छ्रुत्वा वसस्तस्य मैनाकस्य महात्मनः कार्यमेवायध्यो ग्रेयुध्यतं च मनोममः देनः सह मनुज्ञाता मैनाकेन महात्मना शस्साभ्यन्तहितशैवो मानुष्येण ववुष्मता शरीरेण महाशैल शैलेन च महाददौ उत्तमं जवमास्तेय शेषं बन्धानमास्थितः तदो अहं सुशिरं कालं लेखेनाज्ञगमं पदी ततः पश्याम्यहं देवीं सुरसां नागमादरं
समुद्रमध्ये सा देवी वसनं मामवाक्षद मम भक्ष प्रतिष्ठस्तैव मध्ये हरिसद्धमः अधस्तस्त्वां पशयिष्यामि वीदस्त्वं शिरस्य मे एवमुक्ता सुरसया प्राञ्चली प्रणतस्थिताः विवर्णविषण्णवदनो भूत्वा वाग्यं चेतमुदीरयन् रामो दाशरथिश्रीमान् प्रविष्टो दण्डकावनं लक्ष्मणेन सह प्रात्रा सीतया च परन्तपः दस्य सीता हृदा भार्या रावणेन दुरात्मनाः दश्या सकाशं दूतोऽहं कमिष्ये रामचासनात् गर्दुमर्हसि रामस्य साहव्यां विषये सति अथवा मैथिलीं दृष्ट्वा रामं साक्लिष्टकारिणम् आकमिष्यामि देवग्ध्रं सद्यं प्रतिशृणोमि ते एवमुक्ता मया सा तु सुरसा कामरूपिणी अप्रवितनादिवर्धते कच्चिदेशवरो मम एवमुक्तसुरसया दशयो जनमायतः तदो अर्धगुणविस्तारो बभूवं क्षणेन तुः मत्प्राणदिगं शैलव्याधिदं दोमुखां दया तं दृष्ट्वा व्याधिदं शास्यं शश्वं ह्यपरं बभुः तस्मिन् मुहूर्ते च पुनर्बभूवाङ्गसमाद्रगः अभिवद्यासुः तद्भक्त्रं निर्गतोऽहं तदक्षणात् अप्रवितसुरसा देवी स्वेन रूपेण मां पुनः अर्थसिद्ध्यै हरिश्रेष्ठ खर्चसौम्य यथा सुगम् समानाय च वैदेहीं राघवेण महात्मनाः सुखी बलमहाभागो प्रीदास्मि तव वानर तदो अहं साधु साध्विधि सर्वभूतैः प्रसंविदः तदो अन्तरिक्षं विभुवं प्रतोलोहं गरुडायता छाया मे निगृहीता चनच्च भक्ष्यामि किञ्चनः सोऽहं विगतवेगस्तु दिशे दशविलोभयन् न किञ्चित् तत्र पश्यामि येन मे अवहृता गतिः ततो मे बुद्धिरुद्भिन्ना किं नाम कमने मम ईदृशो विघ्न उद्भिन्नो रूपं यत्र न दृश्यते अतोपाकेन मे दृष्टि चोचता पातिता मया ददा अद्राक्षमहं भीमं राक्षसीं सलिलेचया प्रहस्य च महानादमुक्तो अहं भीमयद्धया अवस्थिनमथ सम्भ्रान्तमिदं वाग्यमजोजरं क्वासिगन्धा महाकाय क्षुदिदायामवेपिसिद पक्षप्रीणायते देहं शिरमाहारवर्जितम् पाडमिध्येव तां वाणीं प्रत्यगृह्णाहमं ततः आश्यप्रमाणदिदिहं तस्याः कायमब्बूरयं दस्याशास्यं महद्विवं वर्तते मम भक्षणे न मां साधु बुबुदे मम वा निगृतं घृतं ददो अहं विपुलं रूपं संक्षिप्य निमिषान्तरात् दस्या हृदया माताय प्रपतामि नभस्तवं सा विसृष्टभुजो भीमा पटात लवणाम्पसी मया पर्वतसङ्कास निगृन्दहृतया सती शृणोषि गगतानं च सिन्तानं शारणैः सह राक्षसी सिंहिका भीम शिम्रं हनुमता हता तां हत्वा पुनरेवहं कृध्ये मध्यमाघं स्मरन् कत्वा साहं महान्वानं पश्यामि नखमण्डितं दक्षिणं धीरमुतेर्लङ्घा यत्र च समाभुरि अस्तं दिनकरे यादे राक्षसामिलयम्बुरं प्रविष्टो अहमविञ्छातो रक्षेमिर्भीवनिग्लमैः तत्र प्रविशदस्यापि कल्पान्तघनसन्निभाः अट्टहासं विमुञ्चन्ति नारीघा अभ्युद्धिता पुरः जिकांसन्तीं ततस्तांसु झलग्दक्षिशिरोरुहा सव्यमुष्टिप्राराहेण पराजित्य सुभैरवा प्रदोक्षकाले प्रविशं पीडया अहं दयोनितः अहं लङ्कापुरीवीरनिर्जिता विक्रमेण ते यस्मादस्माद् विजेदाशि सर्वरक्षामि देशत दद्राहं सर्वदात्रं जि इविं विसिन्ध्वान् जनकात्मजां रावणान्तपुरगतो सावश्यं हि सुमध्यका
तदह सीतामश्चन्धो रावणस्य निवेचने सोगसागरमासध्य न भारमुपलक्ष्ये सोचता च मया तृष्टं प्राकारेण समावृतं काञ्चनेन विचित्रेण गृहोपवनमुद्धमं सप्राकारमवलुभ्य पश्यामि बहुबाधवम् अशोकवणिगा मध्ये सिंसुकापादपो वहान् दमाहृद्य च पश्यामि काञ्चनं पदवीतनम् अतूरे सिंसुभावृषात् पश्यामि वरवर्णितं श्यामां कमलपत्राक्षिम् उपर्षन्दाहाशाननं तदेकवासः संवीतां रजोध्वस्तशिरोरुहा सोगसान्दिनीग्यं सीता भर्तृहिते स्थिता राक्षसीभिर्विरोराभि क्रूराभिरसंवृता मांसशोणितभक्षाभिर्व्याघ्रिभिः हरिणीमिव सा माया राक्षसी मध्ये दर्जबाणा मुहुर्मुहुः एकवेणिधरादीना भर्तृचिन्तापरायणा भूमिशय्यासि विरङ्की भर्त्मिनी वेहिमा भवे रावणाद् विनियोरुद्धो मर्दव्यघृतनिश्चयाः कथञ्चित् गृहसाभाक्षी दूर्नसामासिता मया तां दृष्ट्वा दातृषीं दारीं रामपत्नीं यशस्विनीं तत्रैव किं सुपाव्रेश पश्यन्द हनुमवस्थितः ततो हलहवासन्दं काञ्चूणोभिरविर्चितं शृणोजेन्दगम्भीरं रावणस्य निवेचने ददोहं प्रविद्येहे स्वरूपं प्रति संहरन् अहं तु सिंसुपावृषे पक्षीव गहने स्थिते तते रावणे दारच्च रावणच्च महाबल तं देशं समनुप्राब्धा यत्र सीता अभवद् स्थिताः तं दृष्ट्वा वदावरोरोः सीता दक्षो गणेश्वरं सङ्गृह्योः बीनौ बाहुभ्यां परिरभ्य च विद्रुस्ताहां प्रमोद्विग्नां वीक्षमाणां ततस्तत ध्राणां किञ्चिदपश्यन्तीं वेपमानं तपस्विनीं तामुवास दशग्रीव सीतां परमदुःखिताम् अवचिक्रा प्रतितो महुभञ्जासभामिनि यतिष्येध्वं दुदर्भान् मां नापि नन्दसि गर्विते धौमाशावन्दरं सीते भाषामि रुधिरं दवः एतच्छ्रुत्वा वसस्तस्य रावणस्य दुरात्मनः उवाच परमगृद्धा सीतावसनमुद्दमं राक्षसादमरामस्य पर्यामामसि देशसे इक्ष्वाकुकुलनादस्य सुनशं दशस्य अवाश्यं वदतो जिह्वा गतं न पतिदानवः किं जिद्वीर्यं दवानार्य यो मां बर्दुहर्न्दिदा अवहृद्यागतपाप नेता दृष्टो महात्मना न त्वं रामस्य शत्रुषो दाब्ये पश्यन्नभञ्जुजे यञ्जेव अजेया सत्येवाधीर च रवणज्योतिराघव ज्ञानज्ञाः वर्षं वाग्यमेवा मुग्धो दशाननः जज्जालसहसा गोबाचिस्ता इव भावः विवृध्य नयने क्रूरे मुष्टिमुद्यम्ब दक्षिणं मैथिलीं सन्तुमारब्ध स्थिरे हृकृतं तथाः स्त्रीणामध्यात् समुद्भात्य दश्यपार्या दुरात्मना वरामन्दोदरी नाम दयास प्रतिदेशित उद्दक्ष्यमथुरां वाणीं दयासमधुनार्जित सीतया तव किं कार्यं महेन्द्रसमविग्रम देवकन्दर्वकन्याभिर्यक्षकन्याभिरेव च सार्धां प्रभो रमस्वेव सीतया किं करिष्यति तदस्ताभिः समेताभिर्नारिभिः समहाबल प्रसाद्य हतसा नीतो भवनं स्वं निराचर यादेतस्मिन् दशग्रीवे राक्षस्यो विगृतानना सीता निर्भत्यमागे क्रूरैः सुतागणैः तृणवद्भाषितं दासं कनयामाम जानकी दर्जितं च ददादासं सीतां प्राप्य निगर्दतं वृथा गर्जितनिश्चेष्ट राक्षस्य पिसिदाघना रावणाय च दन्देतो सीता वेदो महद्वे तदस्य सहिता शर्वा विगदा च नृद्यमा परिष्युभ्य समुद्धान्तं निद्रावशमुपागता दासु सैव प्रसन्दातु सीता बर्हृते दरता विवव्यग्रनाम्नेना प्रचोचो सुदुःखिता दासामद्यादु समुद्धाय त्रिजडा वाग्यमब्रवीत् आत्मानां गाददशिब्रं न शीता विनशिष्यति
जनगगस्याञ्जासाद्वि स्नुषादसञ्चत स्वप्नो ह्यद्यो मया तृष्टो दारुणो रोपहर्षण रक्षसां च विनोचाय बर्दुरस्याजयाय च असमस्तादुपरिद्रातुं राघवद्राक्षसीगणम् अभिव्याजाम वैदेही मदन्दी मम रोचते दस्या यस्यास्येवन्दिताः स्वप्नो दुःखितया प्रदृश्यते सा दुःखै विविधैर्मुक्ता सुगमाप्नोत्यनुत्तमं प्रणिपातप्रसन्ना हि मैथिली जनकात्मजा ददः शाघ्रीमती बाला भर्दुर्विजयहर्षिता अलोचत्यदि तत्तव्यं भवेयं शरणं हि वै दां साहं दादृशीं दृष्ट्वा सीताया दारुणं दशा चिन्तयामास विभ्रान्तो न स मे निर्वृतं मनः सम्भाषणार्थं च मया ध्यानज्ञया चिन्तितो विधि विश्वागूणां हि वंशस्तु ततो मम पुरस्कृत श्रुत्वा दुगदितं वासं राजर्षि गणपूजिता प्रत्यक्षभाषदमां देवी बाष्पे विहितलोचना कस्त्वं गेण गतं शेहे प्राब्दे वानरपुङ्गवः काचरामेण ते प्रीतिस्मन्ये संहितुमर्घसि दस्यास्तद्वशनं धृत्वा ह्यमभ्रवयं वचः देवी रामस्य बर्दुस्ते सहायो भीमविक्रमः सुग्रीवो नाम विक्रान्तो वानरेन्द्रमहाबलः दश्यमां विद्धिवृद्ध्यं तं हनुमन्तो महागतं पत्राहं प्रेषितुस्तभ्यं रामेण क्लिष्टकर्मणा इतं च पुरुषव्याघ्रः श्रीमान् दाशरथि स्वयं अङ्कुलीयमभिञ्जानमदादुभ्यं यशस्विनी तदिष्यामि द्वया अभ्यन्तं देवी किं करवाण्यहं रामलक्ष्मणयोः नयामि ध्वां किमुद्धरम् एतश्रुत्वा विदित्वा च सीता जनकनन्दिनी आहरावनसुद्मुक्तास्य राघवो मां नयत्विति प्रणम्य शिरसा देवी महमार्यनिरन्दितां राघवस्य मनो नानविञ्चानमयादिशम् अदमा ब्रवीत् सीताः गृह्यतामयमुत्तमं मनिर्येण महाबाहु रामस्त्वामहुवन्द्यते इत्युद्वादु वरारोह मणिप्रवरमद्भुतं प्रायच्छत्तान् परमो दिग्धा वाचा मां सन्निदेशः नतस्तस्यै प्रणम्यहं राजपुत्रै समाहित प्रदक्षिणं परिग्रामद्वे निघाद्युग्धमानस उत्तरं पुनरेवेदं निच्छत्य मनसादया हनुमान् मम वृद्धान्तं वर्धुहर्षसि राघवे यदा शुद्धैव च शिराद्धावुवौ रामलक्ष्मणौ सुग्रीवसहितौ वीराभोवतं तथा गुरुः यद्भन्यता भवेदत्तन्द्वमाशौ जीवितं मम न मां त्रस्यति गागुस्तो म्रियेशाहमनाददे तदश्रुत्वा गरुणं वाक्यं क्रोधो मापपिन्दनः उत्तरं च मया दृष्टं कार्यशेषेण मन्धरं ततो अवर्धते मे कायस्तदा गर्वदसन्निभः युग्धगाङ्क्षिवनं धस्य विना च युधुमारभे तद्भग्नं वनषण्डं तु प्रान्तद्रष्टं बृहद्विजं प्रतिदत्तरो निरीक्ष्यन्ते राक्षस्योः विकृदानला मां च दृष्ट्वा वने तस्मिन् समागम्य ततस्ततः ताः समभ्यागता क्षिप्रं रावणाय च सक्षिरे राजन्वनविदं दुर्गं दवभग्नं दुरात्मना वानरेण किञ्जायः दववीर्यं महाबलः दुर्बुद्धेर्दश्य राजेन्द्र दवविभ्रियकारिण वदमाञ्झायुभिश्शिभ्रं यदासौ विबलं व्रजेत् तच्छ्रुत्वा राक्षसेन्द्रेण वित्सृष्टा प्रतिदन्दया राक्षसाः किङ्करानाम रावणस्य मनोनुघा देशामचीदिसाहस्रं शूलमुद्गरपाणिमां मया तस्मिन् वनोदेशे पर्गेणे निषूदितं देशान्तु हदेशेषे ये ते गत्वा लघुविक्रमाः निगतं च महत्सैन्यं रावणाय सक्षिरे ततो मे पुत्तिरुद्भन्ना शैत्यप्रसादारमग्रमं तत्रस्तान् राक्षसान् हद्वा शतं स्तम्भेन वै पुनः
ललामभूतो लङ्काय ससविद्वांसितो मयः तदब्रहस्तस्य सुतं जम्बुमालीनमदीक्षये राक्षसैर्बहुभिः शार्दं कोरुरूपैर्भयानकैः दमहं बलसम्पन्नं राक्षसं रणगोवितं परिकेणादिघोरेण सूदयामि सहानुकम् तत्दृष्ट्वा रक्षसेन्द्रस्तु मन्त्रिपुत्वान् महाबलान् मदादिभवसम्पन्नान् प्रेयक्ष्यमाणस रावणः परिकेणैव नान् सर्वान् तनामि यमसादनं मन्त्रिपुत्रां सदा सुन्दाः समरे लघुविग्रमान् पञ्चसेनाग्रगारन्त्ये प्रेक्ष्यमाणस रावणः दानकं सहसैन्यान् वै सर्वावेण्य वै सूदयं ददः पुनर्दशग्रीवः पुत्रमक्षं महाबलं बहुभिः राक्षसैः सार्धं प्रेक्षयमास रावणः दम्दु मन्दोदरीपुत्रं कुमारं रणमण्डितं सहसागं समुद्रान्तं पादयोच्च गृहीतदान् सर्मासिनं तदग्रोः प्रायुद्वाः विवक्षयं तमक्षवामधं पक्नं निचञ्चेः सदासन इददन् धत इन्द्रजितं नाम द्वितीयं रावणसुतं याजिदेश सुगगृद्धो बलिनं युद्धदुर्मदं तच्चाभ्यहं बलं सर्वं तं च राक्षसपुङ्गवं नष्टौजसं रणे कृत्वा परं हर्षमुभावं महाही महाबाहु प्रद्येयन महाबलः प्रेक्षितो रावणेनैव सह वीरैर्मथोत्कटैः सो अभिषौज्ञं मां पुत्वा स्वाविञ्जे सावमर्दितं ब्राह्मणे स्तोत्नयो सदुद्वां प्रचोन्दोदिवेदित रज्जुपिच्छपयन्दस्ते ततो मां तत्र राक्षसा रावणस्य समीपं च गृहीद्वी मावुबाणयन् दृष्ट्वा सम्भाषितच्चाहं रावणेन दुरात्मना तुष्टिश्च लङ्कागमनं राक्षसानां च दम्वदं दर्शर्वं च मया तत्र सीतार्थमिति जल्पितम् अस्यास्तु दर्शनाकाङ्क्षी प्राप्तषद्भञ्जनं विभो मारुदश्यतो पुत्रोः वानरो हनुमानहं रामदूतं च मां विद्धि शुक्रीवशशिवं कविं सोऽहं दूध्येन रामस्य ध्वत्सगा समिहागतः शुक्रीवच्च महातेजा सध्वां कुशलमब्रवीत् धर्मर्गाह्यै साहितं हितं बध्यमुवाचः वसतो ऋष्यमुखे मे भर्वते विपुलभद्रवे राघवो रणविघ्रान्तो मित्रन्देहो समबाधक देन मे गदितं राज्य पार्या मे रक्षसाहृदा दद्रसाहाञ्जाहं कार्यं सर्वात्मानं दया मया च गदितं तस्मै वागिना च पदं प्रति तत्र साहाय्य हेदोर्मे समयं गर्दुमर्हसि वालिना कृतञ्जनेः सुग्रीवेण सह प्रभुः चक्रे शक्नि साक्षिगं सत्यं राघवः सह लक्ष्मणः देनवालिनमुद्घाट्य श्रेणैगेण संयुगे वानराणां महाराज कृदुश्च प्रभुः दश्य साहव्यमस्यावि कार्यं सर्वात्मनाद्विह देन प्रस्तापि दुस्तभ्यं समीपविदर्भदः शिब्रापपति सीता नीयतां राघवाय च यावन्नो हरयो वीरा विदुमन्ति बलं तवः वानराणां प्रभो हि न केन विदितपुरा देवतानां सकाशं चे ये कश्यन्ति हिमन्तिदा इति वानरराजन्देः प्रतिमया मैसा जगन्तद गच्छोन्दो प्रधन्निवः देनबद्यो समाजिद्यो रक्षसा गौत्रमर्णव मत्प्रणाहारावणेन दुरत्मना ततो विभीषेण दामदस्य प्रादामहामणि देन राक्षसभञ्जोः याचिता मम कारणात् नैवं राक्षसार्दूल दत्यं देजननिश्चय राजशास्त्रविबोधो हि मार्ग संसेव्यते द्वपरः दूतवध्याचन दृष्टा हि राजशास्त्रेषु राक्षसः दूगेन वेदितव्यं च यदूर्धं हितवादिना हुमवुद्ध्यादेतिः दूतस्यादेतविक्रमः विरूपकरणं दृष्टं न वतोऽस्तिह शास्त्रदः विभीषणेनैव मुक्तो रावणसन्तिदेशदान् राक्षसागेण राक्षन्ध्य लाङ्कूलं दक्ष्यतामिति ततस्तस्य न च घृत्वा मम पुच्छं समन्दतः वेष्टितं सनवच्छैव
जीर्णैः कार्याजयपडैः राक्षसा सिद्धसन्दासहन्ते ते सण्डविक्रमाः तदा अदहन्त मे पुच्छं निघ्नन्तः काष्ठमुष्टिभिः पद्मश्च बहुभिः पाशैर्यन्दरिदश्च राक्षसैः न मे पीडा भवेत् काचित् नितृशो न करिं द्वा नतस्ते राक्षसे शूरा भक्तं मानग्धिसंवृतम् अकोशयद्राजमार्गे नगरद्वारमागता तदो अहं सुमहिधृतं क्षिप्य पुनरात्ममा विमोचयित्वा तं बन्धं प्रसिस्तोः स्थितः पुनः आयसं परिसुं गृह्य दानिरक्षोऽम्बिहं जिदां तदस्तिनो द्वारं वेकनाप्लुतमानहम् पुच्छेन च प्रतिब्धेन धाम्बुरीं साट्टगोपुरां दहां यः समाभ्रान्तो अशभ्रान्तो हवदहं युगान्ताग्निः प्रजाः विनष्टा जानकी व्यग्धं न ह्यदग्धप्रदुष्यते लङ्कायां कचलिद्दोः सर्वा भस्मीकृते पुरे दहदा च मया लङ्कां दग्धा सीता न संशयः रामस्यैः महाद्यज्ञं भवेतं विदधीकृतम् इति चोगसमाविष्ट चिन्तामहभुवादद अदाहं वासमस्रौष्टं सारणानं गवाक्षरां जानकी न च दग्धेति विस्ममोदन्तपाक्षिणां ततो मे बुद्धिरुद्भन्ना श्रुत्वा धामद्भुताम्बिराम् अकन्दजानकीर्ध्य निमित्तैः षोडभक्षिता दीव्यमाने तुलाङ्कूले न मां दहति बालकः हृदयं च प्रहृष्टं मे वादाहुरभिगन्तिनः नैर्मिद्रैः दिष्टार्दैः कारणैश्च महागुणैः ऋषिवाग्यै च सिद्धार्थदैरभवं हृष्टमानसः पुनर्दृष्ट्वा च वैदेहीं विसृष्टदया पुनः ततः पर्वतमासद्य तत्रादिष्टं महं पुनः प्रद्युब्लो महेराहे युष्मद्दर्शनकाङ्क्षयाः तदः भावनचन्द्रार्घ सिद्धगन्धर्वसेयितं बग्धानमहमाग्रये भावतो दुष्टवानिव राघवस्य प्रभावेण भवतां शैव तेजसाः सुग्रीवस्य च कार्यार्थं मया सर्वमनुष्ठितम् एतत्सर्वं मया तत्र यदा वधुबबाधितम् अतो यत्कर्मशेषं तत्सर्वं क्रियतामिति इति श्रीमद्रामायणे सुन्दरकाण्डे 58 सर्गः. Thus, in this Srimad Valmiki Ramayanam Sundarakanda Parayanam, in this 58th Sarga, what are all the discussions had, what are all the visuals seen by Hanuman was explained clearly in this forum. All are requested to chant this mantra, very very powerful mantra. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. जय बोल आंजनेय स्वामी की जय.